गणपति जगते गणपति देवता प्रीत्यर्थे गणपत्यावाहने विनियोगः। ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पत आनशृण्वन् ऊतिभिस्सीदसाधानम् ओं भूर्भुवस्वः वृद्धिबुद्धि सहितं साङ्गं सपरिवारं सायुधं सदृग्दिकं कलशेऽस्मिन् महागणपतये नमः। आवाहयामि स्थापयामि पूजयामि नमो नमः। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं घोषगध्वजं श्रीमन्महागणपतिदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं अक्षता समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तारविन्दयोः अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि महागणपतये नमः। मधुपर्कं समर्पयामि पुनराचमनं समर्पयामि अतः शुद्धोदकस्नानं తీసుకొని లోపల అద్ది కలశానికి విగ్రహానికి పోషణం చేయండి। తచ్చయోగావృణీమహే గాదుం యజ్ఞాయ గాదుం యజ్ఞపతయే దైవే వస్తికస్తునః భక్తికమానుషేభ్యः ఊర్ధ్వం దిగాతుపేదిజం షన్నో అప్తిదిపదే షన్నదుష్పదే ఆవాహిత శ్రీమన్మహాగణపతిదేవతాభ్యో నమః। शुद्धोदकस्नानं समर्पयामि अथ पञ्चामृतस्नानम् ओम आप्याय समेतते विश्वतस्समवृष्ण्यं भवावादस्य संगते भविक्रावणो आदिस्वस्य वादिनः स्वरभिनोमकावणवायों चिदाकर्षत् महागणपतिदेवताभ्यो नमः। पयादि पंचामृताभिषेकं समर्पयामि। मदनीलवेण्डि गंगाद सर्वतीर्थेभ्यो अहागयमर्दने जितैः स्नानं कुरुष भगवान् उमापुत्र नमोस्तुते महागणपतिदेवताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि शुद्ध आचमनं समर्पयामि वस्त्रार्थम् अक्षतां समर्पयामि उपवीतार्थे अक्षतां समर्पयामि आभरणार्थे अक्षतां समर्पयामि महागणपतये नमः। अलङ्करणार्थे